अथ 35 सर्गः। ततः शूर्पणखा वाक्यम् तच्छ्रुत्वा रोमहर्षणम् सचिवानभ्यनुज्ञाय कार्यम् बुद्ध्वा जगामः। तत्कार्यमनुगम्यान्तर्यथावदुपलभ्य च दोषाणाम् च गुणानाम् च सम्प्रधार्य बलाबलम् इति कर्तव्यमित्येव कृत्वा निश्चयमात्मनः स्थिरबुद्धिस्ततो रम्याम् यानशालाम् जगामः। यानशालाम् ततो गत्वा प्रच्छन्नम् राक्षसाधिपः सूतम् सञ्चोदयामास रथः संयुज्यतामिति। एवमुक्तः क्षणेनैव सारथिर्लघुविक्रमः रथम् संयोजयामास तस्याभिमतमुत्तमम्। कामगम् रथमास्थाय काञ्चनम् रत्नभूषितम् पिशाचवदनैर्युक्तम् खरैः कनकभूषणैः मेघप्रतिमनादेन सतेन धनदानुजः। राक्षसाधिपतिः श्रीमान् ययौ नदनदीपतिम् तश्वेतबालव्यजनः श्वेतच्छत्रोदशाननः स्निग्धवैदूर्यसङ्काशस्तप्तकाञ्चनभूषणः दशग्रीवो 20 भुजो दर्शनीयपरिच्छदः हृदशारिर्मुनीन्द्रघ्नो 10 शीर्ष इवाद्रिराट्। कामगम् रथमास्थाय शुशुभे राक्षसाधिपः विद्युन्मण्डलवान् मेघः सबलाक इवाम्बरे सशैलसागरानूपम् वीर्यवानवलोकयन् नानापुष्पफलैर्वृक्षैरनुकीर्णम् सहस्रशः शीतमङ्गलतोयाभिः पद्मिनीभिः समन्ततः विशालैराश्रमपदैर्वेदिमद्भिरलङ्कृतम् कदल्यटविसंशोभम् नारिकेलोपशोभितम् सालैस्तालैस्तमालैश्च तरुभिश्च सुपुष्पितैः अत्यन्तनियताहारैः शोभितम् परमर्षिभिः नागैः सुपर्णैर्गन्धर्वैः किन्नरैश्च सहस्रशः जितकामैश्च सिद्धैश्च चारणैश्चोपशोभितम् आजैर्वैखानसैर्माशैर्बालखिल्यैर्मरीचिपैः दिव्याभरणमाल्याभिर्दिव्यरूपाभिरावृतम् क्रीडारतविधिज्ञाभिरप्सरोभिः सहस्रशः सेवितम् देवपत्नीभिः श्रीमतीभिरुपासितम् देवदानवसङ्घैश्च चरितम् त्वमृताशिभिः हंसक्रौञ्च प्लवाकीर्णम् सारसैः सम्प्रसादितम् वैदूर्यप्रस्तरम् स्निग्धम् सान्द्रम् सागरतेजसा पाण्डुराणि विशालानि दिव्यमाल्ययुतानि च तूर्यगीताभिजुष्टानि विमानानि समन्ततः तपसा जितलोकानाम् कामगान्यभिसम्पतन् गन्धर्वाप्सरसश्चैव ददर्श धनदानुजः निर्यासरसमूलानाम् चन्दनानाम् सहस्रशः वनानि पश्यन् सौम्यानि घ्राणतृप्तिकराणि च अगुरूणाम् च मुख्यानाम् वनान्युपवनानि च तक्कोलानाम् च जात्यानाम् फलिनाम् च सुगन्धिनाम् पुष्पाणि च तमालस्य गुल्मानि मरिचस्य च मुक्तानाम् च समूहानि शुष्यमाणानि तीरतः शैलानि प्रवरांश्चैव प्रवालनिचयांस्तथा काञ्चनानि च शृङ्गाणि राजतानि तथैव च प्रस्रवाणि मनोज्ञानि प्रसन्नान्यद्भुतानि च धनधान्योपपन्नानि स्त्रीरत्नैरावृतानि च हस्त्यश्वरथगाढानि नगराणि विलोकयन् तम् समम् सर्वतः स्निग्धम् मृदु संस्पर्शमारुतम् अनूपे सिन्धुराजस्य ददर्श त्रिदिवोपमम् तत्रापश्यत्स मेघाभम् न्यग्रोधम् मुनिभिर्वृतम् समन्ताद्यस्य ताः शाखाः 100 योजनमायताः यस्य हस्तिनमादाय महाकायम् च कच्छपम् भक्षार्थम् गरुडः शाखामाजगाम महाबलः तस्य ताम् सहसा शाखाम् भारेण पतगोत्तमः सुपर्णः पर्णबहुलाम् बभञ्जाथ महाबलः तत्र वैखानसामाशा वालखिल्या मरीचिपाः
आजाबभूवुर्धूम्राश्च सङ्गताः परमर्षयः तेषाम् दयार्थम् गरुडस्ताम् शाखाम् शतयोजनाम् भग्नामादाय वेगेन तौ चोभौ गजगच्छपौ एकपादेन धर्मात्मा भक्षयित्वा तदामिषम् निषादविषयम् हत्वा शाखया पतगोत्तमः प्रहर्षमतुलम् लेभे मोक्षयित्वा महामुनीन् स तु तेन प्रहर्षेण द्विगुणीकृतविक्रमः अमृतानयनार्थम् वै चकारमतिमान्मतिम् अयोजालानि निर्मथ्य भित्त्वा रत्नगृहम् वरम् महेन्द्रभवनाद्गुप्तमाजहारामृतम् ततः तम् महर्षिगणैर्जुष्टम् सुपर्णकृतलक्षणम् नाम्ना सुभद्रम् न्यग्रोधम् ददर्श धनदानुजः तम् तु गत्वा परम्पारम् समुद्रस्य नदीपतेः ददर्शाश्रममेकान्ते पुण्ये रम्ये वनान्तरे तत्र कृष्णाजिनधरम् जटामण्डलधारिणम् ददर्शनियताहारम् मारीचन्नाम राक्षसम् स रावणः समागम्य विधिवत्तेन रक्षसा मारीचेनार्चितो राजा सर्वकामैरमानुषैः तम् स्वयम् पूजयित्वा च भोजनेनोदकेन च अर्थोपहितया वाचा मारीचो वाक्यमब्रवीत् कच्चित्ते कुशलम् राजन् लङ्कायाम् राक्षसेश्वर केनार्थेन पुनस्त्वम् वै तूर्णमेव इहागतः एवमुक्तो महातेजा मारीचेन स रावणः ततः पश्चादिदम् वाक्यमब्रवीद्वाक्यकोविदः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 35 सर्गः।